अभिवादये अहमस्मि गवीषद् द्विवेदी। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। आदौ प्रमुखवार्ताः। समृद्धस्थायि विश्वस्य निर्माणपरेण सुचिन्तनेन सह G20 इत्याख्यं शिखरसम्मेलनं जोहान्सबर्ग इत्यत्र सम्पन्नम्। प्रधानमन्त्री नरेन्द्र मोदी अनेकैः राष्ट्राध्यक्षैः सह कृतवान् मेलनम्। असौ प्रतिपादितवान् द्विपक्षीयसम्बन्धाः इतोपि भवेयुः दृढाः। देशः अद्य 53तमं मुख्यन्यायाधीशम् आप्नुयात्। राष्ट्रपतिपदासीना न्यायमूर्तेः सूर्यकान्ताय दापयेत् पदस्य गोपनीयतायाः च शपथवचनं। प्रायः सपादैकवर्षं यावत् भवेत् तदीयकार्यकालः। मुम्बै इत्यत्र प्रथमस्य जलपोतध्वंसवहनादिक्षमस्य INS माहे इत्येतस्य विशेषयुद्धपोतस्य औपचारिकरूपेण सम्मेलनं नौसेनायाम् अद्य जायेत। आधुनिकप्रविधियुतः विशिष्टः अस्ति एषः जलपोतः। भारत दक्षिणाफ्रीकादेशयोः मध्ये जायमानायाः गुवाहाटी निकषस्पर्धायाः अद्य तृतीयः दिवसः। भारतीयवेल्लकाः प्रतिष्ठानुगुणं प्रदर्शनं विधाय भारतस्य स्थितिं सम्यक् कुर्युः इति आशास्यते। दक्षिणाफ्रीकादलस्थितिः तावत् सम्प्रति दृढा। सम्प्रति वार्ताः विस्तृतीकृताः। प्रधानमन्त्री नरेन्द्र मोदी दक्षिणाफ्रीकादेशस्य त्रिदिवसीयां यात्रां कृत्वा कतिपयकालानन्तरमेव स्वदेशं प्राप्नुयात्। प्रधानमन्त्री एतस्याः यात्रायाः अवधौ जोहान्सबर्ग इत्यत्र G20 इत्याख्ये शिखरसम्मेलने सहभागितां कृतवान्। असौ तत्र सम्मेलने 3 सत्रेषु समबोधयत्। सत्रगते तृतीये स्वसम्बोधनक्रमे असौ उक्तवान् प्रविधिक्षेत्रीयं चिन्तनं वित्तकेन्द्रितं न स्यात्, अपितु मानवकेन्द्रितं चिन्तनम् अत्र भवितव्यम्। सहैव अनेकैः वैश्विकनेतृभिः सह उपवेशनानि विधाय द्विपक्षीयसहयोगसंवर्धनार्थं चर्चाः तत्र असौ विहितवान्। प्रधानमन्त्री नरेन्द्र मोदी दक्षिणाफ्रीकास्थिते जोहान्सबर्ग इत्यत्र इब्सा इत्याख्ये भारत ब्राजील दक्षिणाफ्रीका संवादमञ्चपरे सम्मेलने सहभागिताम् अकरोत्। एतस्मिन् संवादक्रमे ब्राजील देशस्य राष्ट्रपतिः लूला दा सिल्वा इत्यसौ अथ दक्षिणाफ्रीका देशस्य राष्ट्रपतिः सिरिल रामफोसा इत्यसौ अपि सहभागितां विहितवन्तौ। सत्रावधौ त्रयाणां देशानां मध्ये विभिन्नक्षेत्रेषु सहयोगवर्धनपरा चर्चा जाता। अवधानयोग्यं यत् एतद्धि त्रिपक्षस्तरीयः संवादमञ्चः त्रिषु अपि देशेषु परस्परं सामञ्जस्यार्थम् उत्कृष्टां भूमिकां निर्वहति इति। देशः अद्य 53तमं मुख्यन्यायाधीशम् आप्नुयात्। राष्ट्रपतिपदासीना द्रौपदी मुर्मुवर्या न्यायमूर्तेः सूर्यकान्ताय दापयेत् पदस्य गोपनीयतायाः च शपथवचनं। प्रायः सपादैकवर्षं यावत् भवेत् तदीयकार्यकालः। 19-20सहस्रतमे अब्दे उच्चतमन्यायालये नियुक्तेः पूर्वम् असौ पञ्जाब हरियाणा हिमाचलप्रदेशानाम् उच्चन्यायालयेषु नियुक्तः आसीत्। सिक्खधर्मस्य नवमगुरोः गुरु तेग बहादुर वर्यस्य सार्ध-300तमस्य हौतात्म्यदिवसस्य पूर्वसन्ध्यायां प्रसारिते सन्देशे राष्ट्रपतिपदासीना द्रौपदी मुर्मुवर्या गुरुं प्रति विनम्र श्रद्धाञ्जलिम् अर्पितवती। राष्ट्रपतिवर्या कथितवती यत् गुरु तेग बहादुर वर्यः धर्मस्य, मानवतायाः, सत्यस्य च रक्षार्थं स्वप्राणाहुतिं समर्पितवान्। तदीयः पराक्रमः, त्यागः, निस्वार्थसेवाभावः च सर्वेभ्यः अपि प्रेरणास्रोतत्वेन विद्यन्ते। राष्ट्रपतिः एतदवसरे सर्वान् प्रार्थितवती यत् तदीयजीवनमूल्यानि जीवने सन्धार्य देशे सद्भावस्य, एकतायाः च भावं सर्वे दृढीकुर्युः इति। उपराष्ट्रपतिः CP राधाकृष्णन् वर्यः आन्ध्रप्रदेशस्य पुट्टपर्थी स्थिते प्रशान्तिनिलयम् इत्यत्र श्री सत्यसाई उच्चशिक्षासंस्थान इत्यस्य 44तमे दीक्षान्तसमारोहे सहभागितां कृतवान्।
स्वके संबोधने उपराष्ट्रपतिः निरूपितवान् यत् श्री सत्यसाई बाबा वर्येण तादृशी शिक्षा प्रणाली समुपकल्पिता आसीत् यस्यां सेवा केवलं दायित्वमात्रं न भवति अपितु जीवनपद्धतौ अन्विता भवति। तादृशी प्रणाली या हि निस्वार्थभावार्थं निष्ठार्थम् उत्कृष्टतार्थं च प्रतिबद्धमनुष्यान् सम्पोषयेत्। एतस्मिन्नेव क्रमे यूनः प्रति असौ मादकपदार्थेभ्यः दूरं स्थातुं निवेदनम् अकरोत्। मादकपदार्थाश्रितस्य दुर्व्यसनस्य निराकरणपरं सन्देशम् असौ तत्र उद्घुष्टवान्। सहैव भारतस्य आध्यात्मिकमूल्यानि मानवताभावम् अनुशासनं समर्पणं च प्रसारयितुं युवकान् असौ तत्र प्रेरितवान्। Bhagavan Sri Satya Sai Babaji visualized an education system where service is not an obligation but a way of life. Without we serving the society will not become vibrant, the society will not become good, the society will not take care of itself. We have to build a good society. That cannot happen in dream. That's why we have to love the society, we have to serve the society without any expectation. That is what is the great preachings of our Bhagavan Satya Sai Babaji. भारतीया नौसेना नवेम्बर मासस्य 24 दिनाङ्के नाम अद्य स्वदेशस्तरे युद्धपोतादिनिर्माणाभियाने महत्त्वपूर्णाम् उपलब्धिम् अवाप्नुयात्। मुम्बै स्थिते नौसेनायाः जलपोतनिर्माणाश्रयणे माहे इत्येतस्य श्रेणिकस्य प्रथमस्य जलपोतध्वंसवहनादिक्षमस्य INS माहे इत्येतस्य विशेषयुद्धपोतस्य औपचारिकरूपेण सम्मेलनम् अद्य जायेत। कोचीन शिपयार्ड लिमिटेड इत्येतेन विशेषयुद्धपोतः एषः प्रतिशतम् 80तः अपि अधिकस्वदेशीसामग्रीभिः निर्मितः अस्ति। INS माहे इत्याख्यः विशेषयुद्धपोतः वस्तुतः आत्मनिर्भरभारतरूपोपक्रमदिशि नूतनोपलब्धित्वेन ख्याप्यमानः अस्ति। एतेन युद्धपोतेन हि भारतीयनौसेनायाः प्रविधिगतक्षमतया सह स्वदेशस्तरीये युद्धपोतनिर्माणक्षेत्रे वर्धमाना आत्मनिर्भरता अपि प्रदर्शिता भवति। भारतीय कृषि अनुसंधान परिषदः तत्त्वावधाने अद्य प्रभृति 26 दिनाङ्कं यावत् नवदिल्ल्यां षष्ठक्रमिकस्य अन्ताराष्ट्रिय कृषि विज्ञान सम्मेलनस्य आयोजनं जायेत। सम्मेलनस्य उद्घाटनं तावत् केन्द्रीय कृषिमन्त्री शिवराज सिंह चौहानः कुर्यात्। एतस्मिन् सम्मेलने भारतं समेत्य प्रायः 20 देशेभ्यः 1,000-अधिकाः कृषिवैज्ञानिकाः हितधारकाः संघटनानि बहूनि च भागग्रहणं कुर्युः। कृषि शैक्षणिकानुसंधान विभागीयः सचिवः अथ भारतीय कृष्यनुसंधान परिषदः महानिदेशकः च डॉक्टर ML जाट इत्यसौ कथितवान् यत् आगामि सम्मेलनं कृषिखाद्यप्रणाल्याम् अथ पर्यावरणसंरक्षणे आधारितं भवेत्। असौ उक्तवान् यत् प्रधानमन्त्रिणः मोदिनः प्रेरणया प्राकृतिक्या अथ जैविककृष्या सह कृषिक्षेत्रे जैवविविधतायाम् अपि अवधानं करिष्यते इति। मुम्बै नगरे अल्पसंख्यककार्यमन्त्रालयः अचिरात् एव हज इत्याश्रितस्य राष्ट्रियसम्मेलनस्य आयोजनं विहितवान्। अल्पसंख्यककार्यमन्त्रालयस्य सचिवः सम्मेलनस्य एतस्य अध्यक्षतां कृतवान्। सम्मेलने एतस्मिन् 26-2000तमस्य वर्षस्य सज्जतायाः व्यापकरूपेण समीक्षार्थं समेषां राज्यानां केन्द्रशासितप्रदेशानां हज इत्येतत्सम्बद्धसमितीनां कार्यकारिपदाधिकारिणः सम्मिलिताः अभवन्। सम्मेलनम् एतत् हज समितीनां भारतस्य हज समित्याः च मध्ये सहकार्यं दृढं विधातुम् अथ च अन्येषां प्रमुखक्रियाकलापानां प्रगतेः आकलने केन्द्रितम् आसीत्। ध्यातव्यमस्ति यत् भारतं प्रतिवर्षं 75,000-अधिकैकलक्षसंख्याकान् सुरक्षासौविध्यादिसहकृतान् हजतीर्थयात्रिणः प्रेषयति इति।
जेनेवा नगरे संयुक्तराज्य अमेरिका यूक्रेन रशिया देशानां प्रतिनिधिमण्डलानां मिथः महत्त्वपूर्णम् उपवेशनं जातम्। यूक्रेन रशिया देशयोः मिथः प्रवर्तमानस्य संघर्षस्य समाप्तिः स्थायी समाधानान्वेषणं च एतस्य उपवेशनस्य मुख्यम् उद्देश्यमासीत्। संयुक्तराज्य अमेरिका देशीयाः प्रतिनिधयः वार्ताक्रमे मध्यस्थभूमिकां निर्व्यूढवन्तः। उभाभ्यामपि पक्षाभ्यां स्वकीयः समयक्रमः सुरक्षाचिन्ताः च तत्र समुपस्थापिताः। भारत दक्षिणाफ्रीका देशयोः मध्ये जायमानायाः क्रिकेट क्रीडायाः निकषशृङ्खलायाः द्वितीया स्पर्धा गुवाहाटी क्रीडाङ्गणे परह्यः प्रभृति समारब्धा। अद्य एतस्याः निकषस्पर्धायाः तृतीयः दिवसः अस्ति। भारतीयवेल्लकाः प्रतिष्ठानुगुणं प्रदर्शनं विधाय भारतस्य स्थितिं सम्यक् कुर्युः इति आशास्यते। वस्तुतः दिनद्वयं यावत् दक्षिणाफ्रीकादलेन वेल्लनेन भद्रं प्रदर्शनं कृत्वा भारतीयदले आपीडः वर्धितः अस्ति। एतस्यां स्पर्धायां जयं समर्ज्य तावत् भारतीयं दलं स्पर्धाद्वयान्वितां निकषशृङ्खलां समीकर्तुं प्रयतेत। भारतीयः बैडमिण्टन् क्रीडकः लक्ष्यसेनः ऑस्ट्रेलियन ओपन सुपर 500 इत्येतां प्रतियोगितां विजितवान्। निर्णायके अन्तिमे हि द्वन्द्वे असौ जापान देशस्य क्रीडकं युशी तनाका इत्येतं 21-15, 21-11 इत्याङ्कान्तरालमाध्यमेन पराजितवान्। लक्ष्यसेनात् पूर्वं 17-2000तमाब्दे किदाम्बी श्रीकांत इत्येतेन प्रतियोगिता एषा जिता आसीत्। क्रीडया वस्तुतः न केवलं शारीरिकविकासः प्रत्युत मानसिकविकासः अपि जायते। भारतप्रशासनमपि क्रीडासम्बद्धोपक्रमाणां प्रगत्यै सर्वथा कृतसङ्कल्पमस्ति। छात्रेषु युवजनेषु च क्रीडासंसारं प्रति प्रायोगिकरीत्या अपि अधिकावधानं भवेत्। तदर्थं खेलो इंडिया यूनिवर्सिटी गेम्स इत्याख्यायाः क्रीडाप्रतियोगितायाः आयोजनम् अपि विगतवर्षेषु जायमानम् अस्ति। एतस्याः एव प्रतियोगितायाः पञ्चमसंस्करणस्य उद्घाटनम् अद्य राजस्थानस्य राजधान्यां नाम जयपुरनगरे जायेत। ध्यातव्यमस्ति यत् राजस्थानम् एतस्याः प्रतियोगितायाः प्रथमवारम् आयोजनं करोति। अद्य प्रभृति डिसेम्बर मासस्य 5 दिनाङ्कं यावत् एतस्याः प्रतियोगितायाः आयोजनं भविष्यति, यत्र 5,000,000 क्रीडकाः प्रतिभागं कुर्युः। एतस्याः प्रतियोगितायाः एतस्मिन् क्रमे तावत् प्रथमवारं वालीबाल्, कैनोइङ्ग्, कायाकिङ्ग्, साइक्लिङ्ग् इत्येताः क्रीडाः अपि संयोज्यमानाः सन्ति इति। एतत् हि वार्ता संस्करणम् अधुना सम्पद्यते। अभिनवाभिः वार्ताभिः सह पुनः उपस्थास्यामः। तावन्मङ्गलं भूयात्।